पूजयामि वाहाय नमः दिव्यग्रन्थिं पूजयामि महादेवाय नमः दिव्यग्रन्थिं पूजयामि वृषभध्वजाय नमः चतुर्भुजं पूजयामि गौरीसाय नमः पंचमग्रंथिं पूजयामि रुद्राय नमः षष्ठग्रंथिं पूजयामि पशुपतये नमः सप्तमग्रंथिं पूजयामि भीमाय नमः अष्टमग्रंथिं पूजयामि त्रयंबकाय नमः नवमग्रंथिं पूजयामि नीलकण्ठाय नमः दशमग्रंथिं पूजयामि हराय नमः एकादशग्रंथिं पूजयामि स्मरहराय नमः द्वादशग्रंथिं पूजयामि भवाय नमः त्रयोदशग्रंथिं पूजयामि संभवे नमः चतुर्दशग्रंथिं पूजयामि सर्वाय नमः पंचदशग्रंथिं पूजयामि सदाशिवाय नमः षोडशग्रंथिं पूजयामि ईश्वराय नमः सप्तदशग्रंथिं पूजयामि उग्राय नमः अष्टादशग्रंथिं पूजयामि श्रीकंठाय नमः एकोनविंशतिग्रंथिं पूजयामि नीलकंठाय नमः 20 ग्रंथिं पूजयामि केदारेश्वराय नमः एकविंशतिग्रंथिं पूजयामि केदारेश्वराय नमः नानाविध परिमళपुष्पं समर्पयामि पूలు కూడా వేస్తా ఉన్నాను दशांगधूपमुखञ्च खर्जार विनिवेशितः धूपसुगन्ध दैत्युरन्तं स्वां प्रीणयतु शंकर केदारेश्वराय नमः धूपमाग्रापयामि अय्ये इच्छुच्चनु धूपं योगिनां हृदयेष्व ज्ञानदीपोऽञ्जरो यस्य बाह्यदीपो मया दत्तं गृह्यातं भक्तगौरवान् केदारेश्वरेण अहं दीपं दर्शयामि सदा बहि नैवेद्यं भक्तवात्सलाय दृग्यस्यां त्रयंबकं त्वया केदारेश्वराय महानैवेद्यं समर्पयामि नित्यानन्दस्वरूपान् पथ्यं योगी हृत्कमले स्थिते गौरीशभक्त्या मद्दन्तं ताम्बूलं प्रतिगृह्यतां केदारेश्वरं ताम्बूलं समर्पयामि इम्मे పెట్టారా ఒక్కలు పెట్టారా అక్కడ డబ్బాలో ఉన్నాయి చూడండి అదే ముందు డబ్బాలో గద్దరెడుంటే పస్యం గృహాన్ భగవాన్ భక్త్యా దత్తం మహేశ్వర ప్రయచ్చమే మనస్తిష్టం భక్తానాభీష్టదాయక కేదారేశ్వరేణ అర్ఘ్యం సమర్పయామి దేవేశ చంద్ర संस्कजं ज्योति सूर्यमिनोदितं भक्त्या दास्यामि कर्पूर नीराजनमिदं शिव केदारेश्वर नमः कर्पूर नीराजनं दर्शयामि भूतेश भुवनाधीश सर्वदेवादिपूजिता प्रदक्षिणं कोरमित्वं व्रतं मे सफलं कुरु केदारेश्वर प्रदक्षिणं समर्पयामि हरशंभो महादेव विश्वेश्वर वल्लभ शिवशंकर सर्वत्म नीलकंठ नमोस्तुते केदारेश्वर नमस्कारान् समर्पयामि नमस्कारं చేసుకోండి ప్రార్థన అభీష్ట సిద్ధిం కురుమే శివావ్యయ మహేశ్వర భక్తానాభీష్టదార్థం మూర్తీకృత కళేభర తోరము ఇంకప్పుడే కాదు ఇప్పుడేనా తోరం తీసుకున్నప్పుడు పఠించే ఎక్కర్లేదు తోరం కట్టుకునేటప్పుడు చదివేనా తోరము తీసుకున్నప్పుడు పఠించు మంత్రం కేదార దేవేశ భగవన్న भगवन्ति कापते एकविंशतिते तस्मिन् सूत्रं गृह्णम्यं प्रभो त्वरं कट्टुकोनुटकु प्रटिंचु मंत्रं आयच्च विद्यां च तदा सुखं च सौभाग्य समृद्धिं कुरु देवदेव संसार घोरांबुजनिधौ निमग्नं मां रक्ष केदार नमोस्तु नमस्ते वायुनं इच्चिनప్పుడు पठिంచునది केदार प्रतिगृह्णान्तु केदारो वै ददाति च केदारस्थ कोपाभ्यं केदाराय नमो नमः केदार प्रतिमादान मंत्रम केदार प्रतिमा केदार प्रतिमा यस्माद्राज्य सौभाग्यवर्धिनी तस्मादस्य प्रदानेन मामास्तु श्रीरक्ष इला यस्य स्मृता च परिपूर्णं तदस्तुते कल्पोक्त विधानेन कृतया अनया पूजया केदारेश्वर सुकृत सुप्रसन्नो वरदो भवतु मम इष्टकाम्यार्थ सिद्धिरस्तु केदारेश्वर व्रतकथ चదువుతున్నాను पूजा विधानं संपूर्णम्